ॐ श्रौत्रार्हन्ति चणैर्मुम्नैर्महर्षिभिरहर्तिमन्तोष्टूयमानोऽप्यवणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य द्वितीयस्य पाठस्य तत्र द्वितीयस्य पादस्य तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्य षष्ठस्य पाठस्य तत्र आदौ सर्वादौ अस्माभिः सूत्रं यत् पठितं तद् कृवृवृजिमन्दि निधायः क्युः इति। एतेन सूत्रेण तत्र कृ इत्यादिभ्यः धातुभ्यः क्यु इति प्रत्ययः भवति। तत्र किरणः पूर्णः, ततः वृजनं मन्दनं निधनम् इत्यादीनि उदाहरणानि अस्माभिः साधितानि। ततः धृषेर्धिष च संज्ञायाम् इति सूत्रं पठितम्। धृष धातोः क्यु इति प्रत्ययः भवति, धातोः स्थाने दिश इति च आदेशः भवति। धिषणः गुरुः इति तत्र उदाहरणं साधितम्। तदनन्तरं तत्र नाम स्त्रीलिङ्गे अपि तत्र उदाहरणं दृष्टं धिषणा इति। ततः वर्तमाने अग्रे सूत्रं पठितं वर्तमाने पृषद्बृहन्महज्जगच्चतुर्वच्चा इति। वर्तमानकाले पृषत् बृहद् महत् जगत् एते अतिप्रत्ययान्तः शब्दाः अत्र निपात्यन्ते, तेषां शत्रुवद्भावः अपि भवति। नुमर्थः शत्रुवद्भावः इति अस्माभिः तत्र पठितं। तत्र तदेव पृषद् बृहद् इत्यादीनि एव अत्र उदाहरणानि भवन्ति। तत्र मूले पृषन्ति इति एकम् उदाहरणं दत्तम्, अन्यानि अपि उदाहरणानि अत्र अस्माभिः दृष्टान्येव। ततः संश्चत् त्रिपद्वेहत् इति अग्रिमं सूत्रं पठितम्। एतेपि संश्चदादयः शब्दाः अत्र निपात्यन्ते। संश्चद अर्थात् कुहकः, त्रिपत् अर्थात् छत्रं, वेहद अर्थात् गर्भोपघातिनी इति तत्र अर्थः अपि दृष्टः। किं किम् अत्र निपातितम् इत्यपि व्याख्यादिषु पठितम्। ततः छन्दस्य सानच शूद्रुभ्याम् इति अग्रिमं सूत्रं पठितम्। शुज्रूभ्याम् इति तर्हि शु धातोः जृ धातोः च असानच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। अतः तत्र शवसानः जरसानः इति क्रमशः पथः पुरुषस्य च अर्थे उदाहरणद्वयं दृष्टं। तदनन्तरं रिञ्जिवृद्धिमन्दिसहिभ्यः कित् इति अग्रिमं सूत्रं पठितं। रिञ्ज वृद्धमन्दसः एभ्यः असानच् इति प्रत्ययः भवति, स च कित् भवति। तत्र रुञ्जसानः, वृधसानः, सहसानः इमानि उदाहरणानि पठितानि। अर्थविचारः अपि एतेषां कृतः कोशे, नाम पर्यायशब्दाः अपि दृष्टाः, कोशे विद्यमानः। तदनन्तरम् अर्थेर्गुणः शुट् च इति अग्रिमं सूत्रं पठितम्। ऋधातोः असानच् इति प्रत्ययः भवति, धातोः गुणः अपि च प्रत्ययस्य षुडागमः च भवति इति तत्र सूत्रस्य अर्थः दृष्टः। अर्षसानः इति उदाहरणम् अग्न्यर्थे साधितं। तदनन्तरं सम्यानचस्तुवः इति अग्रिमं सूत्रं पठितं। तत्र समी उपपदे सति स्तु धातोः असानच् इति प्रत्ययः भवति इति अर्थः दृष्टः। असानच् इति न आनच्, इतः एव आनच् इति आरब्धः। अतः
संस्तवानो वाग्मी इति तत्र उदाहरणं साधितं। ततः अग्रे युधिबुधिदृशिभ्यः किच्च इति सूत्रं पठितं। युधादिभ्यः धातुभ्यः येभ्यः आनच् भवति स च कित् भवति। अतः युधानः बुधानः दृशानः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः हुर्च्छेः सन् लुक्छलोपश्च इति अग्रिमं सूत्रं पठितं। तत्र एतेन सूत्रेण सन्नन्तः यः हुर्च्छ धातुः तस्मात् अनच् इति प्रत्ययः सनः च लुक् भवति छकारस्य च लोपः भवति इति तत्र उक्तम्। उदाहरणं तु जुहुराणः इति साधितम्। अतः जुहुराणश्चन्द्रमाः इति तत्र दृष्टं। ततः उदाहरणं साधितं चन्द्रमसः अर्थे। तदनन्तरं श्वितेर्दश्च इति अग्रिमं सूत्रं पठितं। नाम श्वितधातोः आनच् इति प्रत्ययः भवति सन्नन्तात्। ततः सनः लुक् भवति, अपि च धातोः तकारस्य दकारादेशो अपि भवति। शिश्विदानः पुण्यकर्म इति उदाहरणं साधितं। तदनन्तरं त्रिन्त्रिचौ शंसि क्षदादिभ्यः संज्ञायां चानेटौ इति सूत्रं पठितं। शंसधातुः क्षदादिगणे पठिताः च ये सन्ति धातवः तेभ्यः क्रमशः तृन् अपि च तृच् इति प्रत्ययः भवति। तेषाम् अनिट्कत्वं च उच्यते संज्ञायां गम्यमानायां। तत्र शंस्ता शंस्तरौ शंस्तरः इति ततः क्षतिधातोः तत्र क्षत्ता इति उदाहरणं साधितं। क्षत्ता स्यात् सारथौ द्वास्थे वैश्यायामपि शूद्र चेति कोशौ वचनमपि तत्र दृष्टम्। ततः बहुलमन्यत्रापि इति सूत्रं पठितं। मनधातोः त्रीणि वा त्रिचि वा मन्ता, हनधातोः त्रीणि वा त्रिचि वा हन्ता। तदनन्तरं तत्र नप्तृनेष्टृतोष्टृहोतृपौतृभ्रातृ मातृपितृदुहितृ भ्रातृजामातृमातृपितृदुहितृ इति इदं सूत्रम् अस्माभिः पठितं, पठ्यमानं च अस्ति सम्यक्। एते नप्त्रादयः शब्दाः प्रकृतेः तृन् अपि च तृच् प्रत्ययान्ताः निपात्यन्ते। तत्र अस्माभिः एतेषु आरम्भात् नप्तृशब्दे किं किं निपात्यते इति दृष्टं, नेष्टृशब्दे किं किं निपात्यते इति दृष्टं, त्वष्टृशब्दे किं किं निपात्यते इति दृष्टं, होतृशब्दः, पौतृशब्दः, भ्रातृशब्दः, एतावन्तः शब्दाः गते पाठे साधिताः। इतः अग्रे जामातृ इत्यादयः शब्दाः तु साधनीयाः वर्तन्ते। तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। नप्तृनेष्टृतोष्टृ एते त्रिन्द्रजन्ता निपात्यन्ते। नप्तृशब्दस्य व्युत्पत्तिमाः नपतन्त्यनेनेति। नै उपपदे पत्ल गतौ इत्यस्मात् तृनि नयः प्रकृतिभावः। अच्छब्दलोपश्च निपात्यते। नेष्टेत्यत्राह नयतेरिति अणीयप्रापणे इत्यस्मात् प्रत्ययः त्वष्टेत्यत्राह त्युषेरितोत्वमिति। तुषदीप्तौ इत्यस्मात् प्रत्यये इकारस्य अकार इत्यर्थः होतेति। हुदानादनयोरित्यस्मात् प्रत्ययो गुण इति भावः।
पोतेति पूयपवने इत्यस्मात् प्रत्ययः भ्रातेत्यत्राह भ्राजतेरिति भ्राजृदीप्तौ इत्यस्मात् प्रत्ययः इति तत्र एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अधुना अयञ्च गतपाठः अस्माकं क्रमे उणादिषु द्वितीयस्य पादस्य षष्ठः पाठः सम्पन्नः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिषु द्वितीयस्य पादस्य सप्तमः पाठः आरब्धः भवति। तत्र तदेव नप्तृनेष्टृ इत्यादि सूत्रे जामातृशब्दे किं किं निपात्यते इत्येतस्मिन् विषये वयम् अधुना अग्रे पठामः। तत्र कथयति जायां माति जामाता इति। जाया इति उपपदात् मानधातोः तदेव कथयति अग्रे मूले मानपूजायां नलोपः निपात्यते। तर्हि जाया मा तन्वा त्रिज्वा मानपूजायाम् इति तु माता इत्यत्र उच्यमानमस्ति। अस्तु अस्तु। तर्हि जायां माति इत्यत्र तु मा इत्येव धातुः वर्तते जाया उपपदत्वात् मा। अतः जा मा तृन्वा तृच्वा एतेन जामाता जामातरौ जामातरः इत्यादीनि उदाहरणानि अत्र भवन्ति। अप्तृन् इति तु न भवति यतः तत्र जामातृशब्दः न पठितः। अतः अग्रे मातृशब्दः सूत्रे दृश्यते। तत्र मानपूजायां न लोपः इत्युच्यते। मानधातोः तृण्वा त्रिज्वा मातृ माता माता मातरौ मातरः। अप्तृन्तृज् इति तु न भवति यतः मातृशब्दः तत्र स्वसादिषु न पठितः। ततः पिता पातेराकारस्य इत्वं नाम पापाने पारक्षणे इति धातोः त्रीणि वा त्रिजि वा पितृ न पातृ इति जायते। पुनः एतेन सूत्रेण तत्र आकारस्य इत्वञ्च निपात्यते। अतः पिता पितरौ पितरः अत्रापि उपधः दीर्घः तु न भवति अप्तृन्तृचित्यनेन यतः तत्र स्वसादिषु पितृशब्दः न पठितः। ततः दुहितृ इति अन्तिमः शब्दः दृश्यते सूत्रे। तत्र कथयति दुहे स्त्रिच् इड् गुणाभावश्च। अतः दुह् तृ दुह् इ तृ लघुपदः गुणः प्राप्तः भवति परन्तु तस्य अभावः निपात्यते। अतः दुहितृ इति सिद्ध्यति। दुहिता एवं खलु इति विशेषः अत्र भवति। एतत् सूत्रद्वयं नाम नप्तृनेष्टृ इत्यादि सूत्रम् अपि च तृन्तृजौ शंसिषदादिभ्यः संज्ञायाञ्च निटौ बहुलमन्यत्रापि एतत् सूत्रत्रयं वस्तुतः अस्माभिः शब्दाधिकारे अप्तृन्तृ सुश्रिनप्तृ इत्यादि सूत्रपठनवेलायां तत्र स्मृतमासीत् पठितमासीत् व्याख्यादिषु तत्रत्यस्य विचारस्य करणाय। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र मूले व्याख्यायां च सूत्रं यदुक्तं पाठे भेदः दृश्यते। मूले तु दृश्यते सुन्यसेर्न् इति। व्याख्याता किं कथयति सावसेर्न् भेदः अस्ति। प्रायः सूत्रार्थकथने अपि भेदः अस्ति इति भाति। तत्र
सूत्रकाररीत्या पदच्छेदं पश्यामः, नाम मूलरीत्या पदच्छेदं पश्यामः। सुञ् इति सप्तम्यन्तं भवति, असेः इति पञ्चम्यन्तं भवति, ऋन् इति प्रथमान्तं भवति। एवं खलु। तत्र यदि सुञ् इति स्वीकुर्मः, सौ इति न स्वीकुर्मः, तर्हि सूत्रस्य अर्थः भवेत् सुञ् इति उपपदे असुक्षेपणे इत्येतस्मात् ऋन् प्रत्ययः भवति इति। परन्तु सुञ् इति अञ्त् स्वीक्रियते यदि, तर्हि तत्र सावुपपदे, नाम यथा बालमनोरमाकारेण सूत्रार्थः उक्तः तद्वत् सावुपपदे असुक्षेपणे इत्यस्मात् ऋन् इत्यर्थः इति अर्थः लभ्यते। परन्तु तत्त्वबोधिनीं पश्यामश्चेत् तत्र तु सुञ्यसेः इति यथा मूले दृश्यते तद्वदेव वदति। तत्त्वबोधिनीमपि पश्यामः, पठामः। सुञ् उपपदे असुक्षेपणे इत्यस्मात् ऋन् यणादेशः इत्युच्यते। सम्यक्। अतः प्रकृते वस्तुतः सुञ् इति ञित्करणं यत् कृतं वर्तते, तस्य ञित्करणस्य प्रयोजनं किमपि नास्ति। अतः बालमनोरमाकारेण पाठः सम्यगेव उच्यमानः वर्तते। अपि च प्रादिषु सुञ् इत्यपि न दृश्यते खलु, सु इत्येव दृश्यते। एवं खलु। स्थलान्तरे कदाचित् सुञ् इति ञिदव्ययत्वेन चादिषु वा अन्यत्र वा पठितं स्यात् तद्द्रष्टव्यम्। अतः सु इति उपपदे सत्यपि युज्यते इति भाति। विशेषः अन्यः तु द्रष्टव्यः। आम्, तर्हि सु उपपदे असुक्षेपणे इत्यस्मात् ऋन् प्रत्ययः भवति। तर्हि किमायातं? सु अस् ऋ यण् भवति। तदेव कथनमस्ति अग्रे, यणादेशः। स्वस् ऋ, स्वसृ, अप्तृन् इति दीर्घः। सम्यक्। तत्र अप्तृन् च स्वसृ प्रथमः एव शब्दः अस्ति। तेन उपतः दीर्घः गतः। स्वसा स्वसारौ स्वसारः इत्यादीनि तत्र उदाहरणानि भवन्ति। सम्यक्। क्षन्तव्यः, सत्यं। यद्यपि अत्र तु एकमेव उदाहरणं दत्तं, परन्तु सर्वासु विभक्तिषु तेषु च वचनेषु बहूनि उदाहरणानि भवन्त्येव खलु। अस्तु, अग्रिमं सूत्रं यतेर्वृद्धिश्च इत्यस्ति। तत्र यतेः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। वृद्धिः इति प्रथमान्तं भवति। च इति अव्ययपदं भवति। प्रकृते तदेव सुञ्यसे ऋन् इत्यस्मात् सूत्रात् ऋन् इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। यति प्रयत्ने अस्मात् ऋन् वृद्धिश्च इत्यर्थः। ऋन् इति प्रत्ययः भवति, वृद्धिः च भवति। एवं खलु। ततः उदाह्रियते मूले याता इत्यस्ति खलु। तर्हि यत् धातोः ऋन्, यत् धातौ यः अकारः तस्य वृद्धिः यातृ, ऋणः ऋ अवशिष्यते खलु, यातृ। ततः याता, यातरौ, यातरः इत्यादीनि रूपाणि अत्र भवन्ति। व्याख्याता कथयति यातेत्यस्य अर्थमाह भार्यास्तिति मूले। भार्यास्तु भ्रातृवर्गस्य यातरः स्युः परस्परं। भ्रातृवर्गस्य भ्रातॄणां याः भार्याः भवन्ति ताः परस्परं यातरः भवन्ति। व्याख्याता कथयति अमरकोशोऽयं, नाम मूले कोशपङ्क्तिः या उक्ता वर्तते सा अमरकोशस्य पङ्क्तिः वर्तते इति।
सम्यक्। अग्रे सूत्रं पठामः। नञ् च नन्देः, न इति सप्तम्यन्तं भवति, च इति अव्ययं भवति, नन्देः इति पञ्चम्यन्तं भवति। शून्यसेर्रन् इत्यतः रन् इत्यनुवर्तते, यतेर्वृद्धिश्च इत्यतः वृद्धिः इति च अनुवर्तते। तत्र उदाहरणं ततः पूर्वं सूत्रार्थं कथयति। टुनदि स्मृद्धौ, टुनदि समृद्धौ इत्यस्मात् नञ् उपपदे ऋन् इति। तत्र मूले कथयति किं, न नन्दति ननान्दा, एवं खलु। तदेव कथयन्नस्ति। कोऽर्थः, सेवायां कृतायामपि इति शेषः। एवं खलु। ननान्दुः सेवा क्रियते चेदपि न नन्दति, प्रसन्ना न भवति। सर्वदापि किमपि न कृतवती, मम प्रजावती किमपि न कृतवती, सत्कारं न करोति इति सर्वदापि तथा कुचेष्टाम् अथवा सम्यक्तया न व्यवहरति इति लोके दृश्यते खलु। न सर्वाः तथा भवन्ति इति न, परन्तु ताः स्वगृहे तासां, नाम याः ननान्दरः वर्तन्ते, ताः स्वगृहे तत्र ननन्दरः याः वर्तन्ते, ताः स्वगृहे तासामपि ननान्दॄणां सेवां कृत्वा श्रान्ताः खलु जायन्ते। अतः यदा स्वपितुः गृहं प्रति आगच्छन्ति तदा तत्र सेवाम् इच्छन्ति, अस्माकमपि सेवां कुर्यात् अस्माकं प्रजावती इति, अथवा मातृगृहस्थाः। तथापि तासाम् आनन्दः न भवति इति सामान्येन उच्यते, परन्तु लोके दृश्यते अपि तथा। सर्वत्र अयं स्वभावः इति तु नास्ति। तदेव वदति। ऋणि नाम नै उपपदे नद् धातोः, नदी इति अस्ति, यत् नदी इति भवति खलु, टु नदी इति समृद्ध्यर्थकः। इति त्वान्नं भवति। न नन्द् ऋ ननन्द्र। वृद्धिरप्यनेनैव पूर्वसूत्रादनुवर्तते, यतेर्वृद्धिश्च अतः ननान्द्र इति जायते। कथयति मूले इह वृद्धिर्नानुवर्तते इत्येके, तदेव व्याख्याता कथयति मतान्तरमाः इहेति। अत्र मानमाः ननान्दातु स्वसा पत्युरिति मूले उक्तं खलु। ननान्दातु स्वसा पत्युर्ननन्दा, नन्दिनी च सा इति शब्दार्णवः शब्दार्णकोशे एवं दीर्घोऽपि दृश्यते। तथा चेत् ननान्दा ननान्दरौ ननान्दरः, एवं खलु, एवं रूपाणि स्युः। ततश्च येषां मध्ये वृद्धिः नास्ति तेषां मध्ये तु ननन्दा ननन्दरौ ननन्दरः एवमपि रूपाणि भवेयुः। अस्तु। परन्तु तथा चेत् वृद्धिभेदः, पूर्वं तु उदाहरणम् उक्तवान्, न नन्दति ननान्दा, तत्र वृद्धिरपि कृता वर्तते। वृद्ध्यभावपक्षीयं रूपं मूले नास्ति। मूले तु शब्दार्णवेपि ननान्दा इति वर्तते, अपि च यदुदाहरणं दत्तं तदपि ननान्दा इत्येव वर्तते। सम्यक्। अतः वृद्ध्यभावः येषां मते वर्तते तेषां मते तु ननन्दा इति उदाहरणम् अस्माभिः स्वयम् अत्र चिन्त्यं, बुद्धौ स्थापनीयम्। सम्यक्।
ततः अग्रे कः विशेषः इति पश्यामः। आम्, अग्रिमं सूत्रं पश्यामः। दिवेर् दिवेः इति पञ्चम्यन्तं, ऋः इति प्रथमान्तं। तत्र व्याख्याता कथयति, दिवुक्रीडायाम् अस्मात् ऋप्रत्ययः भवति इत्यर्थः। ऋनि प्रकृते ऋविधिः नित्स्वराभावार्थम्। स्वामिनो देवृदेवरौ इत्यमरः। मूले उदाहरणं देवा इत्यस्ति। तर्हि दिवधातोः ऋप्रत्ययः भवति। ततः देवृ इति शब्दः सिद्धः भवति। देवा देवरौ देवरः इत्यादीनि उदाहरणानि तत्र भवन्ति। देवरः इति अकारान्तोऽपि वर्तते, तस्य साधनं प्रकारान्तरेण स्यात्, अग्रे कदाचित् उच्येत। परन्तु ऋकारान्तः यः शब्दः सः तु देवा देवरौ देवरः इति भवति। स्वामिनः देवृदेवरौ इति उक्तं खलु। नाम तदेव स्वामिनः नाम पत्युः यः भ्राता भवति सः देवा वा देवरः वा इति भवति इति भावः। सम्यक्। द्वितीयः वरः इत्यपि क्वचित् निर्वचनं क्रियते, भवतु नाम, परन्तु सः तु अकारान्तः शब्दः। समीचीनम्। अग्रिमं सूत्रम् मयतेर्डिच्च इति अस्ति। मयतेः इति पञ्चम्यन्तं भवति, डित् इति प्रथमान्तं भवति, च इति अव्ययं भवति। तत्र दिवेर् इत्यतः ऋः इत्यनुवर्तते। व्याख्याता कथयति, णीयप्रापणे अस्मात् ऋप्रत्ययः स च डिद् भवति इत्यर्थः। एवं खलु। तर्हि नी ऋ कथयति व्याख्याता, डित्वं टिलोपार्थम्। सम्यक्। डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः इति न्यायेन। अतः नृ नी ऋ, नी इत्यत्र यः ईकारः तस्य लोपः भवति। डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः। न ऋ, नृ इति शब्दः सम्पन्नः भवति। अस्य नानरौ नरः नरं नरौ नृम् इत्यादीनि उदाहरणानि भवन्ति। सम्यक्। व्याख्याता कथयति, स्युः पुमांसः पञ्चजनाः पुरुषाः पूरुषाः नरः इत्यमरः। एते शब्दाः अमरे व्यवह्रियन्ते। अग्रे अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। सव्ये स्थश्छन्दसि। तत्र सव्ये इति सप्तम्यन्तं पदं भवति। स्थः इति तु पञ्चम्यन्तमिति भाति। पश्यामः। छन्दसि इति सप्तमी विभक्तेः एकवचनं भवति। तत्र प्रकृतसूत्रं प्रति नयतेर्डिच् इत्यतः डित् अनुवर्तते, दिवेर् इत्यतः ऋः इति च अनुवर्तते। व्याख्याता कथयति सूत्रार्थं, ष्ठागतिनिवृत्तौ अस्मात् सव्यशब्दे उपपदे ऋप्रत्ययः स च डित् इत्यर्थः। वेदे एषा व्यवस्था। सम्यक्। कथयति, सव्येष्ठ
इति स्थले षत्वार्थमाह। तत्र आदौ तर्हि सव्ये स्थ एतावत्पर्यन्तं वयं प्राप्ताः खलु। नाम तत्र सव्ये इति उपपदे सति ततः स्थाधातोः प्रत्ययः ऋ इति प्रत्ययः कृतः, सः डिद् भवति इत्युक्तं। ततः तत्र डित्वात् इलोपः भवति। का स्थितिः जाता? सव्ये। अत्र अलुक् अपि भवति, नाम सप्तम्याः अलुक् न भवति। यतः सप्तम्याः लुक् न भवति। यतः सव्ये इति सप्तम्यन्तं श्रूयमाणमस्ति खलु। मानवः तत्पुरुषे कृतिबहुलम् इत्यनेन कदाचिदग्रे वक्ष्यते। आं वक्ष्यते। तर्हि सव्ये स्था ऋ तिलोपः, सव्ये स्थृ सव्ये स्थृ इति जायते। तत्र षत्वं कर्तव्यमस्ति अधुना, तदर्थमेव वक्तव्यं। सव्येष्ठ इति स्थले वस्तुतः सव्येष्ठा इति वक्तव्यं व्याख्यात्र, अथवा ऋ वर्णः वा तत्र योजनीयः इति भाति। सव्येष्ठृ सव्येस्थृ इति निष्पन्नमेव रूपं गृह्यते इति सव्येष्ठा इति। सव्येष्ठा सव्येष्ठरौ सव्येष्ठरः इमानि रूपाणि तत्र वक्तव्यानि भवेयुः। परन्तु तत्र षत्वार्थं कति? षत्वार्थमाः अम्बाम्बेत्यत्रेति। तत्र इदं सूत्रं पठ्यते खलु वैदिकं। कथं समग्रम् इति चेत् अम्बाम्बगोभूमि सव्यापद्वित्रिकुशे कुशङ्कुङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः इति। एवं किल? कथयति इत्यत्र स्थास्थिन् स्थॄणाम् उपसङ्ख्यानम् इति वार्तिकं पठ्यते। सव्येष्ठा नाम एतेन वार्तिकेन प्रकृते तत्र षत्वम् उच्यते इति भावः। वस्तुतः तत्र अम्बाम्बगोभूमि सव्यापद्वित्रिकुशे कुशङ्कुङ्गु मञ्जिमञ्जि इत्यादि सूत्रस्य अर्थः कः इति चेत् अम्ब आम्ब गोभूमि सव्य अप द्वित्रि कुशे कुशङ्कु अङ्गु मञ्जि पुञ्जि परमे ततः बर्हिस् दिवि अग्नि एतेभ्यः उत्तरस्य स्थशब्दस्य सकारस्य मूर्धन्यादेशः भवति इत्युच्यते। तत्रैविदम् उक्तं स्था स्थिन् स्थॄणाम् उपसङ्ख्यानं। नाम स्थृ इत्यपि पठनीयः। स्थृ अस्माकं सविधे लब्धः एव अस्ति खलु, ऋन् प्रत्यये परतः। सव्ये स्थृ इति स्थितिः अस्ति खलु, अतः तस्यापि सकारस्य षत्वं वक्तव्यं। यतः अम्बाम्बे इति सूत्रम् अष्टाध्यायस्य तृतीयपादस्य षत्वप्रकरणस्थं भवति। एवं खलु। अतः सव्येष्ठृ इति सव्येष्ठृ इति जायते। षत्वानन्तरं ष्टुनाष्टुः इत्यनेन ष्टुत्वे सति सव्येष्ठृ इति शब्दः जायते। तत् सव्येष्ठा सव्येष्ठरौ सव्येष्ठरः इत्यादीनि रूपाणि अत्र अवगन्तव्यानि। अलुकः विषये व्याख्याता कथेन अस्ति तत्पुरुषे कृतीत्यलुक्, तत्पुरुषे कृतिबहुलम् इत्यनेन अलुक् भवति इति भावः। सव्येष्ठा सारथिः इत्युक्तं खलु मूले, अग्रे च मूले उक्तं सव्येष्ठरौ सव्येष्ठरः नाम द्विवचने बहुवचने च रूपम् उच्यमानमस्ति। व्याख्याता कथयति नियन्ता प्राजिता यन्ता सूतः क्षत्ता च सारथिः सव्येष्ठृदक्षिणस्थौ च इत्यमरः। एवं खलु इति अमरकोशे इत्थं दृश्यते। एवं खलु। एतावान् विशेषः अत्र भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। व्याख्याता इङ्गितं करोति अर्तिसृधृ मूलं पश्यामश्चेत् अर्तिसृधृधम्यम्यष्यति ऋभ्योनिः इति सूत्रस्य
तत्र पदपरिचयम् आदौ प्राप्नुमः। अत्र सूत्रे तद् अर्तिसृधृधम्यं धम्यम्यस्य वितृभ्यः, पुनः वदामि, अर्तिसृधृधम्यम्यस्यति वृतृभ्यः, वृतृभ्यः, तृ इति दीर्घः अस्ति अत्र। अत्र पञ्चमी विभक्तेः बहुवचनान्तमिदं प्रथमं पदं भवति। अनिः इति प्रथमान्तं भवति। अर्ति इत्यादयः के धातवः केषु अर्थेषु अत्र पठिताः वर्तन्ते इति व्याख्याता अर्थविवरणपूर्वकं विग्रहं कथयन्नस्ति, विभज्य धातून् कथयन्नस्ति। अतः व्याख्यातारं पश्यामः। किं कथयति चेत् ऋगतौ सृगतौ ध्रियधारणे धमि धातुः सौत्रः, अमगतौ अशभोजने अवरक्षणे तृप्लवनतरणयोः कति सन्ति? अष्ट वर्तन्ते। एभ्यः अनिप्रत्ययः इत्यर्थः। सम्यक्। तदेव मूले उक्तम्, अष्टभ्यः अनिप्रत्ययः स्यात्। तर्हि प्रथमः धातुः ऋ, अनिप्रत्ययः। तत्र इकारः प्रत्ययावयव एव। अतः ऋ अनि गुणः अरणि, णत्वम् अरणि, अरणि अग्नेर्योनिः इत्युच्यते। एवं खलु। काष्ठविशेषः तत्र व्याख्याता कथयति, निर्मन्थदारुणि त्वरणिर्द्वयोः इत्यमरः। अमरकोशे इत्थमुच्यते। अग्रे धातुः अस्ति सृ धातुः गत्यर्थकः, तस्य सरणिः इति उदाह्रियते। सृ अनि अत्रापि णत्वादिकं धातोः गुणः भवति, णत्वादिकं च गन्तव्यम्। एवं खलु। सरणिः अर्थात् मार्गः इत्यर्थः। धृङ्धारण इत्यस्मात् अनिप्रत्यये धरणिः पृथिवी इत्यर्थः। ततः धम्मधातुः सौत्रः इत्युक्तं खलु। तस्मात् अनिप्रत्यये धमनिः इत्युच्यते, नाडीविशेषः। ततः अम गत्यर्थकः धातुः, अमनिः कोऽर्थः? गतिः। ततः अशनिः, अशधातोः, अशभोजनार्थकात् धातोः अनि अशनिः अर्थात् वज्रविशेषस्य नाम भवति। अवधातोः अनिप्रत्यये अवनिः अर्थात् पृथ्वी इत्यर्थः भवति। तृप्लवनसन्तरणयोः इत्यस्मात् तरणिः, तस्य सूर्यः इत्यपि अर्थः भवति, नौका अथवा नौः इत्यपि अर्थः भवति। इति इमानि उदाहरणानि भवन्ति। अग्रे मूले कथयति, बाहुलकात् रजनिः, रजधातोः अनिप्रत्यये सति रञ्जधातुः। तत्र रजनिः इत्यपि भवति। नकारस्य लोपः च अत्र अवगन्तव्यः। बाहुलकादेव प्रायः रजनिः इति सिद्ध्यति। अग्रिमं सूत्रं पश्यामः। व्याख्यात्रा इङ्गितं क्रियते आङिषुषेः। मूले सूत्रं पश्यामश्चेत् आङिषुषेः सनश्छन्दसि इत्यस्ति। तत्र आङि इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं। शुषेः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं। सानः इत्यपि पञ्चम्यन्तं भवति, छन्दसि इति सप्तम्यन्तं भवति। सम्यक्। अर्तिसृधृधम्येत्यादिसूत्रात् अनिः इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति, आङि उपपदे शुषशोषणे इत्यस्मात् सन्नन्तात् अनिप्रत्ययः इत्यर्थः।
एवं खलु सन्नन्तात् अनिः उच्यमानः वर्तते। उदाह्रियते आशुषुक्षणिः अग्निर्वातश्च। कथयति व्याख्याते शुशुक्ष इति सन्नन्तं धातुः कः? शुष इति खलु। द्वित्वादिकार्याणि कृत्वा शस्य तत्र कत्वं सर्वं षडोः कहसि इत्यादिकं शुशुक स षत्वं शुशुक्ष इति सन्नन्तः प्रयोगः सिद्धः भवति। उपसर्गः योज्यते आशुशुक्ष। तर्हि सन्नन्तात् अनि प्रत्ययः आशुशुक्ष अनि अलोपः अतोलोपः इत्यनेन आशुशुक्ष अनि आशुशुक्षनि णत्वं भवति आशुशुक्षणि विभक्तिकार्ये कृते आशुशुक्षणिः इति सिद्ध्यति। अग्निर्वातश्च अग्नेः अपि अयमर्थः भवति, वायोः अपि अयमर्थः, वायोः अर्थे अपि अयं शब्दः प्रयुज्यते। व्याख्याता कथयति रोहिताश्वो वायुसखः शिखावानाशुषक्षणिः शिखावानाशुषुक्षणिः इत्यमरः। अमरे अपि अयं शब्दः उक्तः वर्तते इति भावः। ततः अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। कृषेरादेश्चः इति। कृषेः इति पञ्चम्यन्तं भवति, आदेः इति षष्ठ्यन्तं भवति, च इति अव्ययपदं भवति, चः इति प्रथमान्तं भवति। अर्तिसृधृ इति सूत्रात् अनिः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति कृषविलेखने अस्मात् अनिप्रत्ययः इत्यर्थः। एवं खलु ककारस्य चकारश्च चर्षणिर्जनः इति उदाह्रियते। जनः मनुष्यः। तर्हि कृ अनि लघुपदगुणः, कृष अनिः कर्ष अनिः, ककारस्य चकारः चर्ष अनि चर्षणि णत्वं चर्षणि विभक्तिकार्ये कृते चर्षणिः इति सिद्ध्यति। पुगन्तलघुपदस्य च गुणः इति व्याख्यात्र उक्तमेव। अस्तु, अग्रिमं सूत्रं पश्यामः। अदेर्मुट्च इत्यस्ति। तत्र अदेः इति पञ्चम्यन्तं भवति, मुट् इति प्रथमान्तं भवति, च इति अव्ययं भवति। सम्यक्। तत्र अर्तिसृधृ इत्यतः अनिः इत्यनुवर्तते। व्याख्याता कथयति अदभक्षणे अस्मात् अनिप्रत्ययः मुडागमश्च प्रत्ययस्य भवति इत्यर्थः। प्रत्ययस्य मुडागमः भवति। सम्यक्। तर्हि अद् अनि मुडागमः अद् मनि अद्मनि विभक्तिकार्ये कृते अद्मनिः, तस्य अर्थः कः? अग्निः। तर्हि अग्नेः नामान्तरमिदं भवति अद्मनिः। एवं खलु। ततः अग्रिमं सूत्रं भवति वृतेश्च। तदेव वृतेः इति पञ्चम्यन्तं च इति अव्ययन्तम् अर्तिसृधृ इत्यस्मात् अनिः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति वृतुवर्तने अस्मात् अनिप्रत्ययः इत्यर्थः। सम्यक्। तत्र लघुपदगुणः भवति वर्त अनि वर्तनि विभक्तिकार्ये कृते वर्तनिः इति सिद्ध्यति। व्याख्याता कथयति सरणिः पद्धतिः पद्या वर्तन्येकपदीति च इत्यमरः।
नाम मार्गः पद्धतिः वा वर्तने शब्दद्वारा व्यवह्रियते। कथयति वर्तिनी इत्यत्र कृदिकारात् इति ङीष्, कृदिकारादत्तिनः ङीषि सति वर्तिनी इत्यपि सिद्ध्यति। परन्तु वर्तिनी इति न सिद्ध्येत्, तथापि वर्तनी इत्येव खलु सिद्ध्येत्। यतः तकारात् परतः इकारः कुतः आगच्छेत्? अतः प्रकृते ङीषन्तः अपि यदि साध्यमानः वर्तते तर्हि वर्तनी इत्येव वक्तव्यमिति मम भाति। अस्तु, यदि मूले एषा चर्चा न कृता अस्ति। मूले किमुक्तं तत्र गोवर्धनस्तु चकारान् मुट् वर्त्मनि इत्याह। सः वर्त्मनिः इत्यपि प्रयोगं कथयति, यद्यपि वर्त्मन् शब्दः अन्यत्र सः भिन्नः। अत्र सः मुडागमं मुटम् अपि अनुवर्त्य वर्त्मनिः इत्यपि साधयति इति भावः। तत्तु कश्चन गोवर्धनाचार्यः स्यात्, सः तथा कथयति। भवतु। अग्रिमं सूत्रं क्षिपेः किच्च इति अस्ति। क्षिपेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। कित् इति प्रथमान्तं भवति, च इति अव्ययं भवति। प्रकृते तदेव अर्ति सृधृ इति सूत्रात् अनिः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति क्षिप्प्रेरणे अस्मात् अनिप्रत्ययः स च किद्वत् भवति इत्यर्थः। कित्वान् गुणः क्षिपणिः एवं खलु इति उदाहरणमत्र सिद्ध्यति। आयुधविशेषः, अस्त्रविशेषः, अतएव मूले कथयति क्षिपणिरायुधम् इति। सम्यक्। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। अर्चिशुचि, मूले सूत्रं पश्यामश्चेत् अर्चिशुचि हुसृपि छर्दिभ्य इसिः इति। अर्चिशुचि हुसृपि छर्दिभ्यः इत्यत्र पञ्चमी विभक्तिः भवति, बहुवचनं च भवति, इसिः इति प्रथमान्तम्। सम्यक्। तत्र व्याख्यात्र सूत्रार्थः उच्यमानः वर्तते। अर्चपूजायां शुच शोके हुदानादनयोः सृप्लुगतौ छद अपवारणे ण्यन्तः छर्दवमने कति सन्ति? 6 सन्ति। एभ्यः इसि प्रत्यय इत्यर्थः। अर्चिरिति इति। तत्र ऋ धातोः व्याख्याता कथयति सान्तोऽयं कः इसि इति प्रत्ययः सान्तः इकारः उच्चारणार्थको वा इति संज्ञकः ग्राह्यः, इति संज्ञकः एव। अतः एव सकारस्य तत्र हलन्त्यमित्यादिना लोपः बाधितुं शक्यः अनन्त्यत्वात्। अस्तु, तर्हि तत्र ऋ नैव प्रथमः धातुः कः पठितः? अर्चपूजा। अर्च इस् मेलयामः चेत् अर्चिस् इति जायते। व्याख्याता कथयति ज्वालाभासोर्नपुंस्यर्चिः इति। तत्र न एतदनन्तरं स्पेस् स्वीकर्तव्यः, न असंहिता। ज्वालाभासोः न पुंसि अर्चिः पुंलिङ्गे न भवति इति भावः। एवं खलु पुल्लिङ्गे न भवति, नपुंसकलिङ्गे भवेत् खलु। अर्चिः अर्चींषि अर्चींषि अर्चिः अर्चिषि अर्चींषि एवं रूपाणि स्युः।
अर्चिर्ज्वाला इति मूले उक्तमेव। अग्रे कथयति व्याख्याता इदन्तोऽप्ययमिति। अन्यानि उदाहरणानि तु वक्ष्यन्ते। कथयति मूले उक्तवान् इदन्तोऽप्ययमिति अग्नेर्भ्राजन्ते अर्चयः इति प्रयोगः दृश्यन्ते। तथा चेत् अर्चिः अर्ची अर्चयः इत्येवं रूपाणि भवेयुः। एवं खलु इति अस्ति। ततः अग्रे उच्यते ण्यन्तात् अर्च्येः अच इः इति इप्रत्यये साधुरिति भावः। कः इदन्तोऽप्ययम् इति कथयति खलु। तत्र कथयनस्ति वा ण्यन्तात् अर्चेः नाम अर्च इ अच इः इति इप्रत्यये साधुरिति भावः। कः अर्चि इति तदेव इत्येके नाम अन्येषां मते, अस्माकं मते नास्ति। तदेव इदन्तोऽप्ययम् इति एके अन्ये कथयन्ति। तस्य प्रकारान्तरेणापि सिद्धिः भवितुमर्हति इति व्याख्यातुः अभिप्रायः। नाम मूलग्रन्थकर्तुः अस्वारस्यमस्ति। इदन्तत्वं यदि अस्यापि अभीष्टं स्यात् तर्हि स्वीकरोति स्म, परन्तु सान्तत्वमेव स्वीकुर्वन् अस्ति। अर्चि इति शब्दस्य इकारान्तस्य च प्रकारान्तरेण सिद्धिं कथयन् अस्ति तावदेव व्याख्याता। ततः अग्रिमः धातुः भवति शुच्, शोकार्थकः। तत्र शोचिर्दीप्तिः इत्युच्यते। तत्र तदेव शुचधातोः प्रकृते इसि प्रत्ययः तस्य इस् इति अवशिष्यते। अतः शोचिस् इति जायते। अतः शोचिः इति रूपं सिद्धं भवति। अस्य कस्मिन् लिङ्गे प्रयोगः इति द्रष्टव्यम्। अत्र व्याख्यात्रा न किमपि उक्तं वर्तते। सः तु अग्रे साक्षात् छादिविषये एव वार्ताम् आरब्धवान् अस्ति। भवतु नाम दीप्तिः इति अर्थः उक्तः। अतः कदाचित् अत्र कोशान्तरम् अस्माभिः द्रष्टव्यं स्यात्। सकृतकल्पद्रुमं पश्यामः। शोचिस् पुल्लिङ्गे अस्ति। तथा न नपुंसकलिङ्गे अस्ति। एवं चेत् शोचिः शोचिषि शोचिंषि इति वक्तव्यम् दीप्तिः इत्यस्मिन् अर्थे। अग्रे धातुः पठितः हुदानादनयोः। तस्मात् इसि प्रत्ययः हु इस् गुणः हो इस् अवादेशः हव इस् हविस् हविः हविषि हवींषि इत्यपि नपुंसकलिङ्गे शब्दः। अग्रे धातुः सूत्रे पठितः सृप्लु गतौ। सृपि इति अस्ति खलु। ततः सृप् असि सृप् अस् गुणः लघुपदगुणः सर्प अस् इस् सर्प इस् सर्पिस् सर्पिः सर्पी सर्पिषि सर्पींषि इति अयं विशेषः अत्र भवति। ततः अग्रे कः विशेषः उच्यमानः अस्ति इति पश्यामः। ण्यन्तः छाद धातुः अस्ति खलु इत्युक्तं खलु। छद अपवारणे ण्यन्तः इति। तत्र कथयति व्याख्याता छादि इति ण्यन्तात् इसि णिलोपे उपधा ह्रस्वमाः इस्मन् इति ह्रस्वः। एवं खलु सूत्रं तत्र पठितं किल। तत्र पठितं वा पठिष्यते इति चिन्तयामि। नैव पठितमस्ति। इस्मन्त्रन् क्विषुचा इति
तेन सूत्रेण किमुच्यते? इस्मन् त्रन् क्वि एषु परतः छादेः उपधायाः ह्रस्वः भवति इति। सम्यक्। अतः तत्र छादि असि णेर्लोपः भवति। छद् असि इति न, इसि, छद् इसि न, छादि छाद इसि, छाद इस्, ततः इस्मन्त्रितेन उपधः ह्रस्वः। छद् इस् छदिः, छदिस्, छदिः छदिषि, छदींषि इत्यादीनि च अत्र रूपाणि भवन्ति। सम्यक्। तत्र अग्रे कथयति छर्दिर्वमनव्याधिः। वस्तुतः छर्दि इति छर्दिः इति वा? आम्, अग्रिमः धातुः छर्द्वमने, एवम् एवम् एवं। तस्मात् इसि प्रत्यये सति छर्दिस्। अस्य व्याख्याता कथयति छर्दति सारेति। तत्तु कोशवाक्यमस्ति, अस्तु, परन्तु ततः पूर्वम् अस्य शब्द नाम अयं शब्दः छर्दिः, छर्दिस् इति कस्मिन् लिङ्गे इति द्रष्टव्यं भवेत्। वस्तुतः इसन्ताः आधिक्येन नपुंसकलिङ्गे एव श्रूयन्ते। शब्दकल्पद्रुमकारे कारः, परन्तु तत्र स्त्रीलिङ्गे कथयति। तथा चेत् छर्दिः, छर्दिषौ, छर्दिषः इति किमपि तत्र वक्तव्यं भवेत्। नाम स्त्रीलिङ्गप्रकरणव्यवस्था अथवा स्त्रीलिङ्गत्वमादाय प्रकृते विभक्तिकार्याणि कर्तव्यानि भवेयुः। अस्तु, पश्यामः। वमनव्याधिः कथयति इदन्तोऽपि, नाम अत्र इदन्तत्वम् आश्रित्यापि छर्दिः, छर्दी, छर्दयः एवं रीत्या उच्यन्ते। वमनव्याधिः, पुनः पुनः वमनम् आगच्छति अथवा वमनसम्बद्धा काचित् व्याधिः। व्याख्याता कथयति तत्र मूले उक्तं खलु किं? छर्दति सारशूलवान्, छर्दति सारशूलवान् कथयति छर्द्यति सारशूलवान्, क्षन्तव्यः, छर्दि अतिसारशूलवान्, एवमेवम् इत्थं विग्रहणीयं मूले। व्याख्याता अत्र कथयति छर्दिश्चातिसारश्च शूलञ्च यस्य सन्तीति विग्रहः। प्रायः कोशवाक्यं स्यात्। यस्य मधुबन्तः प्रयोगः सः छर्द्यति सारशूलवान्, नाम छर्दिः, अतिसारः, शूलञ्च यस्य वर्तते सः। सम्यक् इति एतावान् विशेषः अत्र भवति। अग्रे सूत्रं भवति, आम्, सर्वाणि उदाहरणानि सम्पन्नानि किल गतसूत्रस्य? आं, सम्पन्नानि। अग्रे भवति बृंहेर्नलोपश्च इति अस्ति। बृंहेः इति पञ्चम्यन्तं, नलोपः इति प्रथमान्तं, च इति प्रथमान्तम्, अर्चिशुचि इत्यादि सूत्रात् इसिः इत्यनुवर्तते। सूत्रार्थः भवति व्याख्यात्र उच्यमानः वर्तते बृहिवृद्धौ अस्मात् इसिः नकारस्य लोपश्च। सम्यक्। तर्हि नाम इदित्वान् लभ्यते खलु, अतः बृंह इति जायते। बृंह असि, इसि, बृंह इस्, नकारलोपः, बर्ह् इस्, बर्हिस् इति जायते। उपधः लघुपदगुणः अपि भवति, तदेव व्याख्यात्र उच्यमानं वर्तते उपधः गुणे रूपम्। अतः बर्हिस्, बर्हि, बर्हिषि, बर्हींषि पुल्लिङ्गे व्यवह्रियते वा इति भाति। यथा मूले किमुक्तवान्? बर्हिर्न कुशशुष्मणोः इति। कुशशुष्मणोः इति कथयति, क्वचित् कुशशुष्मणोः इत्येव पाठः सर्वत्रापि। तर्हि कुशार्थे अयं, शुष्मार्थे च अयं शब्दः प्रयुज्यते। तृणविशेषः, सस्यविशेषः भवति खलु कुशः, तस्मिन् अर्थे प्रयुज्यते इति भावः। इति अस्मिन् सूत्रे विशेषः भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च उणादिषु द्वितीयस्य पादस्य सप्तम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।